एकं सुभाषितम् इति शतकात् प्रस्तूयते। यदा किञ्चिदज्ञोऽहं गजैव मदान्धसमभवम्, यदा किञ्चिज्ञोऽहं गजैव मदान्धसमभवं, तदा सर्वज्ञोऽस्मि देववदवलिप्तं मम मनः। यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं, तदा मूर्खोऽस्मीति ज्वर इव मतो मे व्यपगतः। बहु सुन्दरः श्लोकः भर्तृहरिणा उपस्थापितः। अत्र कथितमस्ति यदा किञ्चित् अज्ञः अहं, यदा अहं सामान्यस्य ज्ञानस्य अधिकारी आसम्, अर्थात् यदा अहम् अल्पज्ञानी आसम्, तदा प्रमत्तः गज इव व्यवहारं करोति स्म। मम मनसि बहु अहङ्कारः आसीत्। तदा सर्वज्ञोऽस्मि अभवतवलिप्तं मम मनः, मम मनः तदा अहङ्कारेण परिपूरितं परिपूर्णम् आसीत्। अहं सर्वज्ञः, अहं सर्वज्ञानी, अहं सर्वं जानामि इति अहङ्कारः मनसि आसम्। यदा किञ्चित् किञ्चित् बुधजनसकाशात् अवगतं, यदा अहं ज्ञानिभिः सह आगतः, ज्ञानिभिः सह शास्त्रं शास्त्रस्य ज्ञानं श्रुतवान्, तदा मनसि स अहङ्कारः दुरङ्गतः। अरे मत्तः प्रकाण्डाः पण्डिताः सन्ति, विद्वांसः सन्ति, अहं किञ्चिदपि न जानामि, तदा मम अहङ्कारः दुरङ्गतः। तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। मम अहङ्काररूपः ज्वरः शरीरात् दूरे गतः। मम मनसि यः अहङ्कारः आसीत् यत् अहम् अतीव ज्ञानी अस्मि, परन्तु विद्वद्भिः सह आगत्य स अहङ्कारः दूरं गतः। कथं दूरं गतः? यदा शरीरात् ज्वरः औषधसेवनेन शनैः शनैः प्रगच्छति, तथैव अहङ्काररूपज्वरः मम शरीरात् शनैः शनैः अपगतः अभवत्। अर्थात् ज्ञानम् उररीकृत्य अहङ्कारः न करणीयः, ज्ञानस्य सीमा नास्ति, ज्ञानम् असीमम्। अतः ज्ञानम् उररीकृत्य कदापि अहङ्कारः मनसि न स्थातव्यः। नमो नमः।